सर्वपदार्थ सर्वान् मनोवधान कोई साधिन यहाँ वाचम सरस्वती उपास्ते सद्ब्राह्मणः तस्य कृते सरस्वती प्रसन्ना सति धेनुरूपेण तस्य निकटे वर्तते वसति ताम हर्तुम इच्छतु विश्वामित्र पराजित स्वसारमेव दुःखिताम् विशिष्टा चतुर्मुख ब्रह्मणा भद्रः सरस्वती अपि ब्रह्मणा पित्री एव तस्मात् हेतोः स्वसारमिव दुःखिताम् यदा नन्दिनी धेनुः दुःखिता भवति वसिष्ठा दुःखितां स्वसारमिव तां पश्यति इति उपमानेन वाल्मीकिः एतत् सर्वं ध्वनिमार्गेण विनिवेशयति. अत्र प्रस्तावः कीदृशः इति चेत् तस्याः धेनोः वाग्रूपायाः वेदवाण्याः उपासनाय उपाचनं क्रियते अधीतानां छन्दसाम् उद्देश्यमानानां छन्दसां गृहवत्वाय इति सङ्कल्पः क्रियते. स्मध्यतो समानकोरभ्यां त्रिगिरिवन्ति सन्दर्भे ब्राह्मणैः यद्व्रतम् आचर्यते तद्रक्षाबन्धनं भवति. भगिन्याः हस्ते सोदरः रक्षाबन्धनं करोतु नाम तस्याः प्रयोजनं यत् सरस्वती यदा वसिष्ठस्य स्वसा भवति तस्याः रक्षणं वसिष्ठस्य परं कर्तव्यं भवति. तादृशी एव रीतिः अन्यप्रकारेण रक्षाबन्धनदिवसे अस्माभिः आचर्यते. तस्मात् वयं भारतसर्वकारम् हार्दिकेन धन्यवादेन अभिनन्दामः. समुचितं दिनं श्रावणपूर्णिमा दिनं संस्कृतदिवसरूपेण तैः अस्माभिः तु रक्षाबन्धनं नाम अस्माभिः रक्षाबन्धनं नाम अस्माभिः रक्षाबन्धनं करणीयं किमर्थं देवानां संरक्षणाय. देवानां संरक्षणाय रक्षाबन्धनदिवसः अस्माभिः अवश्यम् आचरणीयः इत्येव सारांशः. रक्षाबन्धनदिवसस्य उपयोगः एवं करणीयः इति भारतसर्वकारेण निर्दिष्टः. तस्मात् हेतोः सर्वकारः नितान्तम् अस्माकं प्रशंसां वर्तते. किन्तु भगिन्याः हस्ते भक्ता रक्षां बध्नाति इत्येतावदेव जानीमः. अस्य अन्तरार्थः अयं भवितुम् अर्हति वाल्मीकिरामायणे यः सूचितः धर्मार्गेण. तस्मात् हेतोः रक्षाबन्धनम् अस्माभिः अवश्यं सर्वैः करणीयं. किमर्थं संस्कृतभाषा संरक्षणाय रक्षाबन्धनम् एवञ्च तादृशरक्षाबन्धनं जीवितान्तं स्वीकृत्य महानुभावाः नितान्तं जीवितसर्वस्वं संस्कृतभाषा प्रचाराय समर्पितवन्तः महोदयाः सुहृत्तमाः. तेषां भूरि भूरि प्रशंसां कर्तुम् इच्छामः. तथापि प्रप्रथमं ये एतैः एवमेव वृत्तान्तम् उपलब्धः तस्मात् हेतोः तं विषयं प्रस्तोतुमिच्छामि. वंशकर्ताया किञ्चित् नामकं किञ्चित् लघुरूपकं मया रचितं. तस्य अभिनयः कदापि केनापि न कृतः. अयं महानुभावः मां तत्र हित्वा निर्वाणविद्यापीठे वार्षिकोत्सवे मम सत्कारम् अरचयत्. तत्र स्वच्छाभिः एतेषां स्वच्छात्राभिः मम प्रतिरचित लघुरूपकस्य अभिनयः कारितः. तस्मात् हेतोः अस्यां सभायाम् एतेषां कृतज्ञतां वहामः प्रकटयामः इति महान् सम्बोधः अनुभूयते. एते विद्यालयसम्बन्धाः अपि च
जो नकेवल गर्भ में सुधु वार्ड दल होती समधिकम भांती एतेषां अग्रजाः सुष्मादिसन्मानः अस्माकं मृत्युञ्जयाः यतो हि भूपायनी वदन्ति हिन्दीभाषायां सतीक्षा सतीक्षास्ति एकगर्वम् अन्यस्मिन् अन्यस्मिन् समये एकस्य गुरोः सकाशे अधीतवन्तः ते सतीक्षा भवन्ति तस्मात् हेतुः अधुनैव पञ्चनिमेषेभ्यः पूर्वं एते मां वदन्ति इमम् अस्माकम् अग्रजसदृशाः इति तेन वयं पुष्पम् अनुगृहीता स्मः श्लोकप्रवीणाः एते भवन्ति अष्टावधानिनः सन्ति श्रीकृष्णाचार्यसङ्काशाः सन्ति श्रीकृष्णाचार्यस्फुरद्रूपाः भवन्ति प्रभाकरशब्दस्य सार्थक्यम् एते वदन्ति प्रधानमहन्ति अपि च एतेषां शिष्यभूताः गभीरान्यशास्त्रिणः मया तत्र वाराणस्यां दृष्टा ते महानुभावाः एतान् उद्दिश्य बहु अवदन् तत् द्वारा अपि एते अस्माकं चरपण्डिताः जायन्त जयन्ति ते सुहृतविशेषसङ्गताः जयन्ति ते सुहृतविशेषसङ्गताः श्रियः पतौ निरतिविशेषसम्भृताः श्रियः पतौ निरतिविशेषसम्भृताः गुरुद्विजप्रणतिशेषलालसाः गुरुद्विजप्रणतिविशेषलालसाः सुहृत्तमाः हृदयविशेषवित्तमाः सुहृत्तमाः हृदयविशेषवित्तमाः एवं न करणीयं महामहापाध्यायपदवीप्राप्त्यनन्तरं तथा न करणीयम् हलो एतैः वचनैः वयम् अधुना प्रभाकरमहोदयान् स्वस्य वाग्बलं प्रदर्शयितुं प्रार्थयामः